श्रीगणेशाय नमः। अथ श्री ब्रह्मांड विजय श्रीशिव कवच। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभागो श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः। ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं। स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम्। अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः। यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः। वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः। यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः। यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयं ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य
फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेत् ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाधीशः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः
इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु
चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद् ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेत् ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु।
प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु।
ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद् ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेत् ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु।
ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयम् अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा
चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्।
ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयम् अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च
मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः
जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयम् अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीशाम्ब सदाशिवार्पणमस्तु। नारद उवाच शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम। श्रीनारायण उवाच कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्डविजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यस्य राजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीविनाम् अस्त्रे शस्त्रे जले वहनौ सिद्धिश्चेन्नास्ति संशयः यद्धृत्वा पठनात् बाणः शिवत्वं प्राप लीलया बभूव शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो
साम्बो भूद्धारणाद्यतः त्रैलोक्यविजयी राजा हिरण्यकशिपुः स्वयं हिरण्याक्षश्च विजयी चाभवद्धारणाद्धिसः यद्धृत्वा पठनात् सिद्धो दुर्वासा विश्वपूजितः जैगीषव्यो महायोगी पठनाद्धारणाद्यतः यद्धृत्वा वामदेवश्च देवलः पवनः स्वयं अगस्त्यश्च पुलस्त्यश्च अभवद् विश्वपूजितः। ॐ नमः शिवायेति च मस्तकं मे सदावतु। ॐ नमः शिवायेति च स्वाहा भालं सदावतु। ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु। ॐ ह्रीं क्लीं हूं शिवायेति नमो मे पातु नासिकाम्। ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु। ॐ ह्रीं श्रीं हूं संसारकर्त्रे स्वाहा कर्णौ सदावतु। ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु। ॐ ह्रीं महेशाय स्वाहा चाधरं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा केशान् सदावतु। ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षः सदावतु। ॐ ह्रीं श्रीं क्लीं मे रुद्राय स्वाहा नाभिं सदावतु। ॐ ह्रीं ऐं श्रीं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु। ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भ्रुवौ सदावतु। ॐ ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु। ॐ ह्रीं ईश्वराय स्वाहा चोदरं पातु मे सदा। ॐ श्रीं ह्रीं मृत्युञ्जयाय स्वाहा बाहू सदावतु। ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करौ मम। ॐ महेश्वराय रुद्राय नितम्बं पातु मे सदा। ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु। ॐ सर्वेश्वराय सर्वाय स्वाहा पादौ सदावतु। प्राच्यां मां पातु भूतेशः आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैरृत्यां स्थाणुरेव च पश्चिमे खण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरिशः पातु चैशान्याम् ईश्वरः स्वयं ऊर्ध्वे मृडः सदा पातु चाधो मृत्युञ्जयः स्वयं जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं वै भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतं दशलक्षजपेनैव सिद्धिर्भवति निश्चितं यदि स्यात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवं तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाखोक्तम् अतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य फलं नार्हन्ति षोडशीं कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धेषु मनोयायी भवेद्ध्रुवम् इदं कवचम् अज्ञात्वा भवेत् यः शङ्करप्रभुं शतलक्षं प्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्री सांब सदाशिवार्पणमस्तु।